ॐ देवी महागौर्यै नमः। श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्वनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम्। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो। कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। ॐ देवी महागौर्यै नमः। श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढ़ा चतुर्भुजा महागौरी यशस्वनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्यानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम्। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो। कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। ॐ देवी महागौर्यै नमः। श्वेते वृषे समारूढ़ा श्वेतांबरधरा शुचिः
महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्वनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम्। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो। कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। ॐ देवी महागौर्यै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्वनीं। पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम्। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो। कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। ॐ देवी महागौर्यै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु
मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्वनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम्। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। ॐ देवी महागौर्यै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्वनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम। पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम्। सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। ॐ देवी महागौर्यै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः।
वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्वनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। ॐ देवी महागौर्यै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेवप्रमोददा या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्वनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। ॐ देवी महागौर्यै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेवप्रमोददा या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा
महागौरी यशस्वनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। ॐ देवी महागौर्यै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्वनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। ॐ देवी महागौर्यै नमः। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्वनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम्
अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरूधरां महागौरी भजेम पटाम्बरपरिधानां मृदुहास्यानानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणिरत्नकुण्डलमण्डितां प्रफुल्लवन्दनापल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम् सर्वसङ्कटहन्त्री त्वं हि धन ऐश्वर्यप्रदायिनीं ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहं सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवाद्यप्रिया अद्या महागौरी प्रणमाम्यहं त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् ओङ्कारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो गृहो च पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो।